ಎಲ್ರಿಗೂ ನಮಸ್ಕಾರ. ಇವತ್ತು ಧನ್ತೆರಸ್ ಹಬ್ಬ. ಈ ಹಬ್ಬದಿಂದಲೇ ದೀಪಾವಳಿಯು ಶುರುವಾಗುತ್ತದೆ. ಧನ್ತೆರಸ್ ಅಂದರೆ ಧನ ಸಂಪತ್ತನ್ನು ಕೊಡುವ ತ್ರಯೋದಶಿ ಎಂದು. ಹಾಗಾಗಿಯೇ ಧನ್ತೆರಸ್ ಅನ್ನು ಧನತ್ರಯೋದಶಿ ಎಂದು ಕೂಡ ಕರೆಯಲಾಗುತ್ತದೆ. ಇದು ತುಂಬಾ ಶಕ್ತಿಶಾಲಿ ದಿನ, ಏಕೆಂದರೆ ಈ ಬಾರಿ ಧನ್ತೆರಸ್ ಅತ್ಯಂತ ಶಕ್ತಿಶಾಲಿ ಹಾಗೂ ಅಪರೂಪಕ್ಕೆ ಬರುವ ಬ್ರಹ್ಮಯೋಗದ ದಿನ ಬಂದಿದೆ. ಹಾಗಾಗಿ ಇವತ್ತು ನಾವು ಮಹಾಲಕ್ಷ್ಮಿ ತಾಯಿಯ ಅತ್ಯಂತ ಶಕ್ತಿಶಾಲಿ ರೂಪವಾದ ಕೋಲಾಪುರ ಮಹಾಲಕ್ಷ್ಮಿ ತಾಯಿಯ ಮಂತ್ರವನ್ನು ಕೇಳುವ. ಈ ಮಂತ್ರವನ್ನು ಶಿವದೇವರೇ ಹೇಳಿರುವುದು. ಈ ಮಂತ್ರವನ್ನು ಇವತ್ತು ಬೆಳಿಗ್ಗೆ, ಸಂಜೆ ಹಾಗೂ ರಾತ್ರಿ ಮಲಗುವ ಮೊದಲು ತಲಾ 108 ಬಾರಿ ಭಕ್ತಿ ವಿಶ್ವಾಸದಿಂದ ಧನಲಕ್ಷ್ಮಿ ತಾಯಿಯನ್ನು ನೆನಪಿಸಿಕೊಂಡು ಕೇಳಿದ್ರೆ ಈ ವರ್ಷ ಪೂರ್ತಿ ಕೋಟಿ ಪಟ್ಟು ಅಧಿಕ ಧನ ಲಾಭವಾಗ್ತದೆ, ಸಾಲಬಾಧೆ ದೂರವಾಗ್ತದೆ, ಸುಲಭವಾಗಿ ಹಣ ಸಂಪಾದನೆ ಮಾಡುವ ಸೌಭಾಗ್ಯ ದೊರೆಯುತ್ತದೆ, ಅಖಂಡ ಸೌಭಾಗ್ಯತ್ವ ದೊರೆಯುತ್ತದೆ, ದರಿದ್ರತೆ ಎಂದಿಗೂ ಕಾಡುವುದಿಲ್ಲ. ಈ ಮಂತ್ರದಲ್ಲಿ ದರಿದ್ರತೆ ಆಶು, ಅಂದರೆ ತಕ್ಷಣ ನಾಶವಾಗುತ್ತದೆ ಎಂದು ಹೇಳಿದ್ದಾರೆ ಮತ್ತು ಸುಖ ಸಮೃದ್ಧಿಯೂ ದೊರೆಯುತ್ತದೆ. ಈ ಮಂತ್ರದಲ್ಲಿ ಮಹಾಲಕ್ಷ್ಮಿ ತಾಯಿಯನ್ನು ಕಾಮಧೇನು ಸ್ವರೂಪಿಣಿ ಎಂದು ಕರೆಯಲಾಗಿದೆ. ಹಾಗಾಗಿ ಈ ಮಂತ್ರವನ್ನು ಯಾವ ಭಕ್ತರು ಇವತ್ತಿನಿಂದ ಕೇಳಲು ಶುರು ಮಾಡಿ ಸತತವಾಗಿ 48 ದಿನಗಳ ಕಾಲ ಕೇಳುತ್ತಾರೋ ಅವರ ಎಲ್ಲಾ ಮನೋಕಾಮನೆಗಳು ಈಡೇರುತ್ತವೆ. ಇವತ್ತು ಮಹಾಲಕ್ಷ್ಮಿ ತಾಯಿಯ ಪೂಜೆ ಮಾಡುವ ಸಮಯ ಸಂಜೆ 4ರಿಂದ 8 ಗಂಟೆಯ ಮಧ್ಯದ ಸಮಯ. ತಾಯಿಗೆ ತುಪ್ಪದಿಂದ ದೀಪವನ್ನು ಹಚ್ಚಿ ಮತ್ತು ಮಲ್ಲಿಗೆ ಹೂವನ್ನು ಇಡಿ. ನೈವೇದ್ಯಕ್ಕೆ ಗೋಧಿ ಪಾಯಸವನ್ನು ಅರ್ಪಿಸಿ. ನಂತರ ಅಗರಬತ್ತಿ ಬೆಳಗಿ ಆರತಿ ಮಾಡಿ. ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ, ನಾರದ ಮಹರ್ಷಿಗಳು ಯಾವ ದೇವರ ಪರಮ ಭಕ್ತರು ಎಂದು. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಬಿ, ಶ್ರೀ ವಿಷ್ಣು ದೇವರ ಪರಮ ಭಕ್ತರು. ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ವಿಲಾಸಿನಿ ಎಂ. ವಿಲಾಸಿನಿಯವರೇ, ಭಕ್ತಿ ಮಾಡುವುದನ್ನು ಬಿಡ್ಬೇಡಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡುವ. ಧನ್ತೆರಸ್ ಅಲ್ಲಿ ತೆರಸ್ ಎಂದರೇನು? ಎ ದಶಮಿ, ಬಿ ಏಕಾದಶಿ, ಸಿ ದ್ವಾದಶಿ, ಡಿ ತ್ರಯೋದಶಿ. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ. ಬನ್ನಿ, ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಧನ್ತೆರಸ್ ವಿಶೇಷ ಶಿವಪ್ರೋಕ್ತ ಕೋಲಾಪುರ ಮಹಾಲಕ್ಷ್ಮಿ ಮಂತ್ರವನ್ನು ಕೇಳುವ. ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಓಂ ಶ್ರೀ ಕೋಲಾಪುರ ಮಹಾಲಕ್ಷ್ಮಿಯೇ ನಮಃ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ. ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನ್ ಅನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. ನೀವು ಆನ್ಲೈನಿಂದ ಕುಂಕುಮವನ್ನು ಖರೀದಿಸಲು ಇಚ್ಛಿಸಿದರೆ ಈ ವಿಡಿಯೋದಲ್ಲಿ ಟ್ಯಾಗ್ ಮಾಡಿದ ಕುಂಕುಮವನ್ನು ಖರೀದಿಸಬಹುದು. धनदं श्रद्दधानानां सद्यः सुलभकारकम्। धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणम्। धनदं श्रद्दधानानां सद्यः सुलभकारकम्। धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणम्। धनदं श्रद्दधानानां सद्यः सुलभकारकम्। धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणम्। धनदं श्रद्दधानानां सद्यः सुलभकारकम्। धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणम्। धनदं श्रद्दधानानां सद्यः सुलभकारकम्। धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणम्। धनदं श्रद्दधानानां सद्यः सुलभकारकम्। धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणं। धनदं श्रद्दधानानां सद्यः सुलभकारकं धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणं। धनदं श्रद्दधानानां सद्यः सुलभकारकं धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणं। धनदं श्रद्दधानानां सद्यः सुलभकारकं धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणं। धनदं श्रद्दधानानां सद्यः सुलभकारकं धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणं। धनदं श्रद्दधानानां सद्यः सुलभकारकं धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणं। धनदं श्रद्दधानानां सद्यः सुलभकारकं धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणं। धनदं श्रद्दधानानां सद्यः सुलभकारकं धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणं। धनदं श्रद्दधानानां सद्यः सुलभकारकं धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणं। धनदं श्रद्दधानानां सद्यः सुलभकारकं धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणं। धनदं श्रद्दधानानां सद्यः सुलभकारकं धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणं। धनदं श्रद्दधानानां सद्यः सुलभकारकं धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणं। धनदं श्रद्दधानानां सद्यः सुलभकारकं धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणं। धनदं श्रद्दधानानां सद्यः सुलभकारकं धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणं। धनदं श्रद्दधानानां सद्यः सुलभकारकं धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणं। धनदं श्रद्दधानानां सद्यः सुलभकारकं धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणम्। धनदं श्रद्दधानानां सद्यः सुलभकारकम्। धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणम्। धनदं श्रद्दधानानां सद्यः सुलभकारकम्। धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणम्। धनदं श्रद्दधानानां सद्यः सुलभकारकम्। धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणम्। धनदं श्रद्दधानानां सद्यः सुलभकारकम्। धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणम्। धनदं श्रद्दधानानां सद्यः सुलभकारकम्। धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणम्। धनदं श्रद्दधानानां सद्यः सुलभकारकम्। धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणम्। धनदं श्रद्दधानानां सद्यः सुलभकारकम्। धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणम्। धनदं श्रद्दधानानां सद्यः सुलभकारकम्। धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणम्। धनदं श्रद्दधानानां सद्यः सुलभकारकम्। धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणम्। धनदं श्रद्दधानानां सद्यः सुलभकारकम्। धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणम्। धनदं श्रद्दधानानां सद्यः सुलभकारकम्। धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणम्। धनदं श्रद्दधानानां सद्यः सुलभकारकम्। धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणम्। धनदं श्रद्दधानानां सद्यः सुलभकारकम्। धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणम्। धनदं श्रद्दधानानां सद्यः सुलभकारकम्। धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणम्। धनदं श्रद्दधानानां सद्यः सुलभकारकम्। धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणम्। धनदं श्रद्दधानानां सद्यः सुलभकारकम्। धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणम्। धनदं श्रद्दधानानां सद्यः सुलभकारकम्। धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणम्। धनदं श्रद्दधानानां सद्यः सुलभकारकम्। धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणम्। धनदं श्रद्दधानानां सद्यः सुलभकारकम्। धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणम्। धनदं श्रद्दधानानां सद्यः सुलभकारकम्। धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणम्। धनदं श्रद्दधानानां सद्यः सुलभकारकम्। धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणम्। धनदं श्रद्दधानानां सद्यः सुलभकारकम्। धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणम्। धनदं श्रद्दधानानां सद्यः सुलभकारकम्। धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणम्। धनदं श्रद्दधानानां सद्यः सुलभकारकम्। धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणम्। धनदं श्रद्दधानानां सद्यः सुलभकारकम्। धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणम्। धनदं श्रद्दधानानां सद्यः सुलभकारकम्। धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणम्। धनदं श्रद्दधानानां सद्यः सुलभकारकम्। धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणम्। धनदं श्रद्दधानानां सद्यः सुलभकारकम्। धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणम्। धनदं श्रद्दधानानां सद्यः सुलभकारकम्। धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणम्। धनदं श्रद्दधानानां सद्यः सुलभकारकम्। धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणम्। धनदं श्रद्दधानानां सद्यः सुलभकारकम् धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणम्। धनदं श्रद्दधानानां सद्यः सुलभकारकम् धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणम्। धनदं श्रद्दधानानां सद्यः सुलभकारकम् धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणम्। धनदं श्रद्दधानानां सद्यः सुलभकारकम् धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणम्। धनदं श्रद्दधानानां सद्यः सुलभकारकम् धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणम्। धनदं श्रद्दधानानां सद्यः सुलभकारकम् धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणम्। धनदं श्रद्दधानानां सद्यः सुलभकारकम् धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणम्। धनदं श्रद्दधानानां सद्यः सुलभकारकम् धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणम्। धनदं श्रद्दधानानां सद्यः सुलभकारकम् धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणम्। धनदं श्रद्दधानानां सद्यः सुलभकारकम् धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणम्। धनदं श्रद्दधानानां सद्यः सुलभकारकम् धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणम्। धनदं श्रद्दधानानां सद्यः सुलभकारकम् धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणम्। धनदं श्रद्दधानानां सद्यः सुलभकारकम् धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणम्। धनदं श्रद्दधानानां सद्यः सुलभकारकम् धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणम्। धनदं श्रद्दधानानां सद्यः सुलभकारकम्। धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणम्। धनदं श्रद्दधानानां सद्यः सुलभकारकम्। धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणम्। धनदं श्रद्दधानानां सद्यः सुलभकारकम्। धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणम्। धनदं श्रद्दधानानां सद्यः सुलभकारकम्। धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणम्। धनदं श्रद्दधानानां सद्यः सुलभकारकम्। धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणम्। धनदं श्रद्दधानानां सद्यः सुलभकारकम्। धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणम्। धनदं श्रद्दधानानां सद्यः सुलभकारकम्। धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणम्। धनदं श्रद्दधानानां सद्यः सुलभकारकम्। धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणम्। धनदं श्रद्दधानानां सद्यः सुलभकारकम्। धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणम्। धनदं श्रद्दधानानां सद्यः सुलभकारकम्। धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणम्। धनदं श्रद्दधानानां सद्यः सुलभकारकम्। धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणम्। धनदं श्रद्दधानानां सद्यः सुलभकारकम्। धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणम्। धनदं श्रद्दधानानां सद्यः सुलभकारकम्। धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणम्। धनदं श्रद्दधानानां सद्यः सुलभकारकम्। धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणम्। धनदं श्रद्दधानानां सद्यः सुलभकारकम्। धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणम्। धनदं श्रद्दधानानां सद्यः सुलभकारकं धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणम्। धनदं श्रद्दधानानां सद्यः सुलभकारकं धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणम्। धनदं श्रद्दधानानां सद्यः सुलभकारकं धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणम्। धनदं श्रद्दधानानां सद्यः सुलभकारकं धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणम्। धनदं श्रद्दधानानां सद्यः सुलभकारकं धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणम्। धनदं श्रद्दधानानां सद्यः सुलभकारकं धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणम्। धनदं श्रद्दधानानां सद्यः सुलभकारकं धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणम्। धनदं श्रद्दधानानां सद्यः सुलभकारकं धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणम्। धनदं श्रद्दधानानां सद्यः सुलभकारकं धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणम्। धनदं श्रद्दधानानां सद्यः सुलभकारकं धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणम्। धनदं श्रद्दधानानां सद्यः सुलभकारकं धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणम्। धनदं श्रद्दधानानां सद्यः सुलभकारकं धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणम्। धनदं श्रद्दधानानां सद्यः सुलभकारकं धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणम्। धनदं श्रद्दधानानां सद्यः सुलभकारकं धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणम्। धनदं श्रद्दधानानां सद्यः सुलभकारकं धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणम्। धनदं श्रद्दधानानां सद्यः सुलभकारकं धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणम्। धनदं श्रद्दधानानां सद्यः सुलभकारकं धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणम्। धनदं श्रद्दधानानां सद्यः सुलभकारकं धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणम्। धनदं श्रद्दधानानां सद्यः सुलभकारकं धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणम्। धनदं श्रद्दधानानां सद्यः सुलभकारकं धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणम्। धनदं श्रद्दधानानां सद्यः सुलभकारकं धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणम्। धनदं श्रद्दधानानां सद्यः सुलभकारकं धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणम्। धनदं श्रद्दधानानां सद्यः सुलभकारकं धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणम्। धनदं श्रद्दधानानां सद्यः सुलभकारकं धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणम्। धनदं श्रद्दधानानां सद्यः सुलभकारकं धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणम्। धनदं श्रद्दधानानां सद्यः सुलभकारकं धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणम्। धनदं श्रद्दधानानां सद्यः सुलभकारकं धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणम्। धनदं श्रद्दधानानां सद्यः सुलभकारकं धनलाभो भवेदाशु नाशमेति दरिद्रता। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणम्।